तर्हि गणेशवन्दनां कृत्वा आरम्भं कुर्मः। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। तर्हि यावत् वयं गतदिवसे पठितवन्तः ततः अग्रे किञ्चित् वयं सरामः। अवागच्छत् इत्यस्य अभिप्रायः वर्तते। किम् उक्तवान् आसं ह्यः? अवागतवान्। आम्, दियः विकल्पः। भवन्तः प्रतिदिनं सेवाम् अकरिष्यन् चेत् समाजस्य अपि निश्चयेन लाभः अभविष्यत्, अभविष्यन्, अभविष्यन्, अभविष्यत्। द्वितीय विकल्पः अस्ति महोदय। भवती वदति द्वितीयः विकल्पः। अभविष्यन्। अभविष्यन्। अभविष्यत् पहला विकल्प। अर्चना महोदया वदति अभविष्यत्, अन्ये वदन्ति अभविष्यन्। किं भविष्यति? अन्यः मधु महोदय। प्रथमः अस्ति महोदय अभविष्यत्। आं महोदय। प्रथमः एव, यतोहि अत्र अस्ति समाजस्य अपि निश्चयेन लाभः। तर्हि लाभः अथवा अत्र अपि समाजानां तत्र भवेत् तदापि चिन्तयितुं शक्नुमः, किन्तु मूलरूपेण अत्र लाभः अस्ति। लाभानुसारम् अत्र क्रिया भवति। तर्हि लाभः अभविष्यत् न? आं महोदय। प्रथमः। आं महोदय। अकरिष्यन् भवन्तः अस्ति बहुवचन लाभः इत्यर्थे एकवचन लाभः भवति अभविष्यत्। समाजस्य अभविष्यत् न लाभः। आं महोदय स्पष्टम्। निवारितवान् इत्यस्य लङ्लकाररूपं वर्तते। तर्हि तद्वदिष्यति दिवाकर महोदय। आं महोदय। निवारितवान् निवारयत्। निवारयत् महोदय। तर्हि प्रथमः, द्वितीयः, तृतीयः, चतुर्थः कः विकल्पः? तृतीयः विकल्पः न्यवारयत् न? आं शोभनम्। अत्र वारितवान् इत्यस्य स्थाने अवारयत् भवति न? भवितुं शक्नोति। यथा गतवान् अगच्छत् तथैव वारितवान् अवारयत्। तत्र नि उपसर्ग युक्तः, तदनन्तरम् इकारस्य पश्चात् अकारः अस्ति, यतः यणसन्धिः भविष्यति। इको यणज्, अतः न्यवारयत् इति भविष्यति। उचितं सानजन्तरूपं चिनुत। सानच् अन्तरूपं यदस्ति तस्य चयनं कुर्वन्तु इति। वीक्षमाणः, वीक्षमाण, वीक्षन्, वीक्षणः। प्रथमः विकल्पः अस्ति महोदय। वीक्षमाणः प्रथमः विकल्पः। आम्, अत्र भविष्यति वीक्षमाणः। अत्र सर्वत्र तु सम्यक् प्रकारेण यदि पश्यन्ति चेत् स्पष्टता भवति यत् एतानि रूपाणि न सन्ति। चित्तचन शांतजन्य रूप क्या होता है? किम? शांतजन्य रूपम, इसका अर्थ क्या है? एतदस्ति सानच अंत रूपम। सानच प्रत्यय जिसके अंत में है ऐसा रूप, सत्र सानच। क्या कोई आप शब्द बता सकते हैं जो प्रत्यय शानच से अंत हो? सानच अभी तो जैसे इसी में दिया गया है, यदि एवं प्रकारेण अन्यम् उदाहरणं पृच्छति न भवती? कुछ
कोई एक शब्द जिसके अंत में शानच प्रत्यय हो। यथा एक निमेष, तत्र संस्कृत सत्री सानच। शानच में वान या मान ऐसा लगता है क्या? आम शानच में प्रत्यय में अंत में मान या वान ये आम सत्री सानचयोः मध्ये तत्र मान यथा गत शक्तिमान न हाँ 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 बलवान एवं प्रकार। हनुमान। एक निमेष इतोपि अहम् उदाहरणानि वदामि। हनुमान जैसे है। न हनुमान किम आम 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 तत्र किमस्ति, तत्र यथा मुख्यरूपेण अत्र वान् मान् न अत्र अन्ते यद् भवति तत्र सानच् न आन् मान् अथवा कर्तुं शक्नुमः। आन् मान् कृदन्तमध्ये पाणिनि वर्येण तत्र कृतमस्ति। क्रियमाणः अपि शानच प्रत्यय अस्ति महोदय। आम् यथा तु अत्र क्रियमाणः आम् तदपि मम किञ्चित् आगतमासीत् स्मरणे। आम् क्रियमाण वीक्षमाण जी महोदय जी। एवं प्रकारेण चलतु। शानच में मान ही होता है वो। किम् उक्तवती तत्र? तर्हि यत्र आनमान यथा एधमान विद्यमान अत्रापि शानच प्रत्ययः अस्ति न। द्वितीयं व्याकरणानुसारं आन् न यत्र अस्ति यथा पुषाण मुषाण, तर्हि अत्र आण इति नकारान्त तस्य तु प्रयोगः नाम व्याकरणानुसारं यथा तत्र कुत्र नकारस्य कुत्र नकारस्य प्रयोगः भवति तथानुसारम् अत्र परिवर्तनं भवत्। अन्यथा तु अत्र पुषाण आण अस्ति अथवा आन् न। तर्हि एवमेव अत्र भवति। अस्तु अग्रे चलामः। जी गुरुदेव धन्यवाद। चितचन प्रत्ययौ भवतः संभावनार्थे निश्चय समवार्थे किम संभावनार्थे भवति। संभावनार्थे अन्ये निश्चय संभावना अस्ति महोदय। कश्चित् गृहे कानिचन अरण्ये कहातोपि संभावना तत्र संभावना एव इत्युक्ते अस्ति वा? आम् सम्यक्। तत्र पश्यन्तु विकल्पानुसारेणमपि ज्ञातुं शक्नुवन्ति। यथा समाप्त्यर्थे तु भवति एव, नैरन्तर्यार्थे तु नैरन्तर्यार्थे अपि न भवति। यथा तत्र कश्चित् कश्चन राजा आसीत् न, तत्र कथासु एवं प्रकारेण एव डाट् डाट् देशे कश्चित् राजा आसीत् अथवा कश्चित् राजा निवसति स्म एवं प्रकारेण तत्र भवति। तर्हि कश्चित् न कश्चित् काचित् एवं प्रकारेण तत्र लिङ्गानुसार किञ्चित् न, यथा किञ्चित् ज्ञानं कश्चित् प्रश्नः काचित् वार्ता न, लिङ्गानुसारं तत्र परिवर्तनं भवति। तर्हि अत्र नैरन्तर्यता तु न दृश्यते। द्वितीयं निश्चयार्थः अपि नास्ति। अत्र किमस्ति संभावना न,
तर्हि संभावनार्थे चित् चन प्रत्यययोः प्रयोगः भवति। कदाचित् गुरुः कैश्चित् शिष्यैः सह विनूतनया नौकया कञ्चित् देशं प्रति। अत्र पश्यन्तु, चित् प्रत्ययस्य प्रयोगः अस्ति, कैश्चित् कञ्चित् न, तर्हि लिङ्गानुसारं प्रयोगः। कैश्चित् शिष्यैः एतस्य सर्वनामविशेषणरूपेण कैश्चित् अस्ति, तृतीया बहुवचनं कैः चित्, कैश्चित्। अत्र द्वितीया विभक्तेः एकवचनरूपेण कञ्चित् इति अस्ति न, देशः देशं, तर्हि कः कं, तर्हि कञ्चित् कञ्चित्। अस्मिन् वाक्ये अव्ययानि कानि? पहला विकल्प प्रथमः विकल्पः कः वदति? मैंने बोला। अर्चना महोदय वदति प्रथमः विकल्पः। मधु महोदय? प्रथमः ध्वनिः भवत्याः न आगच्छति। अस्तु, स्मिता महोदय? अत्र अव्ययपदानि अस्ति, द्वितीयविकल्पः तु प्रत्ययः अस्ति महोदय। तत् प्रत्ययः अव्ययः किञ्चित् स्पष्टं नास्ति। कस्मिन् विकल्पे? अत्र पश्यन्तु, चतुर्थात् विकल्पात् वयं पश्यामः। देशम् आसीत्, तर्हि तत् न, अत्र तु सन्देहः एव नास्ति, यतोहि देशम् अत्र कर्मरूपेण अस्ति, आसीत् क्रिया। गुरुः शिष्यैः नौकया, अत्र तु स्पष्टमेव। अव्ययम् इत्युक्ते न व्ययं भवति, न तस्य कस्मिन्नपि लिङ्गे भवति। यथा प्रातः, तर्हि प्रातः अभवत् चेत् प्रातः एव, सायं सायमेव, तत् कुत्रापि परिवर्तनं न भवति। तर्हि तथैव अव्ययस्य अपि वार्ता भवति। अत्र कैश्चित् कञ्चित् इति किमस्ति? यदि एतत् त्यजामः, अपि तु विनूतनया प्रस्थितवान्, द्वयमपि द्वयोः परिवर्तनं भवति। अत्रापि यदि चित् चन् अस्ति, एतयोः अपि तु नाम सप्त विभक्तिषु तथा च त्रिषु लिङ्गेषु एतेषां प्रयोगः भवति। तर्हि एते तु अव्ययः इति अस्ति, वक्तुमेव न शक्नुमः, अव्ययं नास्ति। अन्ते किं वद? कदाचित्, सः, प्रति, न, यतोहि सः अपि अव्ययः। यथा सर्वत्र तृतीया विभक्तौ तु प्रयुक्तः भवति, किन्तु सः, समं, साकं, सार्धं, न, सर्वत्रापि तथैव। किन्तु सर्वत्र नाम केवलं अव्ययरूपेणैव अस्य प्रयोगः भवति। न, यथा गृहं प्रति, वाटिकां प्रति, विद्यालयं प्रति, सर्वत्र प्रति भवति, किन्तु अत्रापि अव्ययरूपेण। न, कदाचित् अपि अव्ययः अस्ति। तर्हि कदाचित्, सः, इतोपि प्रति, अन्यत्र सर्वत्रापि। प्रथमः विकल्पः अस्ति महोदय। अत्र प्रथमः विकल्पः सम्यक् अस्ति वा महोदय? आम् आम् आम्, अत्र प्रथमः विकल्पः सम्यक् भविष्यति। तर्हि यदि अव्ययानि शब्दाः नास्ति, तत्र चित् चन् कानि प्रत्ययः अस्ति, तत् किं भवति महोदय? यदि प्रश्नः अस्ति चित्, अस्मिन् वाक्ये चित् प्रत्ययः कानि? तर्हि कैश्चित् कञ्चित् भविष्यति। चित् प्रत्यय विषये पृच्छति चेत् नाम अव्ययरूपेण तु न भवति, किन्तु प्रयोगं यदा नाम अन्यानि अव्ययानि न सन्ति, तर्हि चिन्तयितुं शक्नुमः। किन्तु किमस्ति, एतस्य प्रयोगः सर्वेषु लिङ्गेषु भवति, तदर्थम् अव्ययः
इति वक्तुं न शक्नुमः, अव्ययः अस्ति इति। तस्मादेव अत्र कदाचित् सः प्रति अत्र अस्ति। इतोपि तत्र क्रिया अपि दत्ता अस्ति, विनूतनया, नवीन इत्युक्ते नवीनया, विशिष्टरूपेण नूतनतया, न न्यू, बोट् माध्यमेन न। तर्हि अत्रापि क्रियायाः सहायकरूपेण अत्र कर्तुः नौकया विनूतनया इत्यस्य नौकायाः विशेषणम् अस्ति। नौकया तृतीया विभक्ति एकवचन, नौका नौकया, आम् तथैव विनूतनया विशेषणं पृच्छति तदा तु कर्तुं शक्नुमः, कैश्चित् विनूतनया कञ्चित्, एवं प्रकारेण विशेषणानि अत्र सन्ति। हसति इति क्रियापदम् अस्ति। कर्म अकर्मक भाव है। किम्? अकर्मक भाववाचक संज्ञा। कर्मक भाववाचक संज्ञा। अस्तु, अन्यः क्रिया क्रिया अन्यः कश्चित्? अस्तु, सम्यक् वदति भवती। अत्र अकर्मकम् अस्ति न। यदि अत्र पृच्छति चेत् नाम पदं नाम किं, न कीदृशं पदं, हसति इति कीदृशं पदम् अस्ति, तदा तत्र भविष्यति परस्मैपदी न। परस्मैपदम् अस्ति। इतोपि अत्र कर्मकत्वं किमस्ति अस्य? अकर्मकं, सकर्मक नास्ति, अकर्मकक्रिया अस्ति। भवादिगणीय एतस्य अधिकारी असूयति। तर्हि अत्र वदिष्यति, नाम अहं वदामि। दीप महोदय, महोदय। मंत्रिणे मंत्रिणा मंत्रिणं मंत्री। एकम् अधिकारी मंत्रिणा असूयति। अस्तु, अत्र वदिष्यति अनुपमा महोदय, भवती वदतु। अधिकारी मंत्रिणे असूयति। आम्, तत्र असूया अर्थे का विभक्ति भवति? चतुर्थी भवति। चतुर्थी विभक्ति भवति महोदय। अत्र मन्त्री इति मन्त्री मंत्रिणौ मंत्रिणः न। एवं प्रकारेण अग्रे तत्र चतुर्थी विभक्तौ भवति मंत्रिणे। यथा भवत् शब्दः भवति खलु, भवते न, भगवन् भगवते, राजन् तत्र राज्ञे, तथैव मंत्रिणे अत्र भविष्यति चतुर्थी विभक्ति एकवचने। अत्र सप्तमी विभक्तिः नास्ति न, यथा पुस्तके, फलके, बालके। अत्र चतुर्थी विभक्ति एकवचनम् अस्ति, मंत्रिणे। अधिकारी मंत्रिणे असूयति। ज्ञातवन्तः सर्वेपि? आम् महोदय। वन्दमानः इत्यत्र कः प्रत्ययः अस्ति? नीलम महोदय। शानच् प्रत्यय। सानच्, सत्री सानच् शानच् प्रत्यय महोदय। तब सानच् प्रत्यय, सत्यम। मान वान वार्ता जाता आसीत् न, तर्हि अत्र वन्दमानः सानच् प्रत्ययः। अत्र कः
बालकं जानाति इत्यस्मिन् वाक्ये रिक्तस्थानाय यथोचितं सत्रन्तं रूपं चिनुत। सत्रन्तम् इत्युक्ते सत्रि प्रत्ययन्तं रूपं किमस्ति? सत्रि। सत्रि इत्युक्ते तत्र वर्तमानकाले तस्य निरन्तरतां द्योतयति न? तर्हि क्रीडन् क्रीडन्तं क्रीडता क्रीडते। क्रीडन पहला क्रीडन्तम् अर्चना महोदय वदति क्रीडन्, नीलम महोदय वदति क्रीडन्तम्, क्रीडन्तम् मधु महोदय क्रीडन् अथवा अनुपमा जी भवती वदतु। क्रीडन्तं महोदय तृतीया आम् या यतोहि क्रीडन्तं बालकं जानाति आम् क्रीडन्तु बालकं अत्र जानाति। त्यजन्तु केवलम् अत्र बालकं पश्यन्तु। बालकस्य विशेषणम् अस्ति बालकः इति कस्मिन् लिङ्गे? द्वितीया विभक्ति एकवचने। अतः अत्रापि द्वितीया विभक्ति एकवचने भविष्यति। अत्र तृतीया अस्ति क्रीडता न? क्रीडते चतुर्थी, क्रीडन् प्रथमा, यथा पठन् लिखन् गच्छन् खादन् पिबन्। क्रीडन्तं, तर्हि क्रीडन्तं बालकं कः क्रीडन्तं बालकं जानाति? युष्माभिः रिक्तस्थानाय यथोचितं विकल्पं चिनुत। उपविश्यन्ते, उपविशथ, उपविश्यद्वे, उपविश्यते। तर्हि किं भविष्यति? युष्माभिः उपविश्यद्वे उपविश्यद्वे पूजा जी किं भविष्यति? अत्र तु बहुवचनवाक्ये अस्ति युष्माभिः। उपविश्यन्ते भवति महोदय। अत्र अस्ति मध्यमपुरुषस्य बहुवचनं न? युष्माभिः तृतीया विभक्तेः बहुवचनं न? युष्मद् शब्दरूपस्य तृतीया विभक्तेः बहुवचनं। तर्हि तृतीया इत्युक्ते मध्यम युष्मद् इति अस्ति मध्यमपुरुषः न? मध्यमपुरुषस्य रूपं। तर्हि तस्य बहुवचने एकवचने द्विवचने बहुवचने तर्हि किं भविष्यति? अत्र उपविश्यद्वे उपविश्यद्वे इड् वै महि न? तर्हि उपविश्यद्वे। ज्येष्ठेन वयं रिक्तस्थानाय यथोचितं विकल्पं चिनु। आहूयते, आहूयावहे, आहूयामहे, आहूये। तृतीय विकल्पः महोदय। आम् भूयवे अहूयामहे तृतीय विकल्पः बहु पठितवन्तः आयुयामहे आहूये, आहूयावहे, आहूयामहे न? अस्तु। आरभत इत्यस्य विभज्य रूपं चिनुत। आरभत, आ अरभत, आ अरभते, आ अरभत, अ आरभत। प्रथमः अस्ति महोदय। आ अरभत। प्रथम आ अरभत प्रथम विकल्पः महोदय। आ अरभत। सर्वे वदन्ति प्रथमः विकल्पः एव। लाक् करोमि तर्हि। अत्र पश्यन्तु आरभत मध्ये अत्र प्रथमे विकल्पे तृतीये विकल्पे अत्र आङ् प्रत्ययः भवति न? पि आङ् न? तर्हि आङ् इत्यस्य आ, तर्हि आ चतुर्थः विकल्पः तु न भविष्यति, कट् अभवत्।
अत्र विकल्पत्रयं रभते अरभते अस्ति, द्वितीयः विकल्पः अपि नास्ति। तर्हि आ आरभत अनन्तरम् आ आरभत किं भविष्यति? अब यतोहि प्रथमा विभक्ति एकवचने तत्र अरभत भवति, किन्तु मध्यमपुरुषस्य बहुवचने तत्र तकार मध्ये हलन्त न भवति। तथैव एतद् रूपम् अस्ति आ अरभत, एतदेव भविष्यति न। सम्यक्। राजनेतारः प्रजानां कल्याणं कामयन्ते इत्यस्य लृटि भविष्यत्काले परिवर्तनं कुरुत। महोदय द्वितीया राजनेतारः प्रजानां कल्याणं कामिष्यन्ते। अन्ये किं वदन्ति? द्वितीया महोदय कामिष्यन्ते। महोदय कामते। यतोहि अत्र तृतीये चतुर्थे तु भविष्यति एव न, स्पष्टता अस्ति न सर्वेषां, केवलं प्रथमे द्वितीये च। तर्हि प्रथमः विकल्पः अस्ति कामयिष्यते एकवचने। अत्र आरम्भे का वार्ता भवति? काम राजनेतारः। तर्हि राजनेता राजनेतारौ राजनेता ऋकारान्तस्य बहुवचनं न, नेतृशब्दस्य बहुवचनं। तर्हि अत्र द्वितीयः विकल्पः एव सम्यक् भविष्यति। क्रियायाः निरन्तरतां सूचयितुं प्रयोगः क्रियते। प्रथमः विकल्पः केवलं सत्रिप्रत्ययस्य, सानच् प्रत्ययस्य तु भिन्न तत्र बल बुद्धिमान् धीमान् एवं प्रकारेण भवति खलु न। दोनों किं? दोनों निरंतर केवल शत्रु प्रत्ययस्य अस्ति महोदय। निरन्तरतां तु मन्ये सत्रिप्रत्ययस्य एकं सूत्रम् अस्ति, इदानीं तद् न स्मरामि। किं सूत्रम्? मन्ये ममापि अनुसारं तु अत्र केवलं सत्रिप्रत्ययस्य एव भविष्यति प्रथमः। अत्र एकं सूत्रमस्ति, इदानीं विस्मरन् अस्मि। तत् अहं कक्षायाः अनन्तरं दृष्ट्वा अहं सूचयिष्यामि न एतस्मिन् विषये। अस्तु, एकनिमेषं स्क्रीन्शाट् स्वीकरोमि तस्य। मन्ये सत्रिप्रत्ययः किम्? शानच् प्रत्यय निरन्तरता नहीं होता। एतत् नाम तदेव एकं सूत्रं तु अस्ति। इदानीं मम स्मरणे, यतोहि सामान्यदृष्ट्या तु न भवति, यथा उदाहरणं पश्यामः चेत्, किन्तु व्याकरणं किं वदति न, व्याकरणे मूलरूपेण। हाँ गुरुजी, मेरे पास एक व्याकरण की किताब है जिसमें शानच प्रत्यय के बारे में एक लाइन लिखी है, मैं बोलूं क्या? हाँ पठतु। शानच प्रत्यय का प्रयोग शक्ति प्रत्यय के स्थान पर होता है। शक्ति प्रत्यय का प्रयोग परस्मरी पदी धातुओं के साथ होता है, जबकि शानच प्रत्यय का प्रयोग आत्मनेपदी धातुओं के साथ होता है। शानच प्रत्ययांत पदों का प्रयोग विशेषण रूप में अलग अलग वचनों में होता है। हाँ, तो तदेव इसीलिए तो इसका प्रयोग सत्रिसानच दोनों साथ में प्रयोग रहता है ना, सत्रिसानच ही बोलते हैं प्रत्यय। अब वही इसका एक सूत्र है, मुझे भी स्मरण नहीं आ रहा है। संभवतः तो तृतीय विकल्प ही होना चाहिए, निरंतरता न, क्योंकि साथ में ही ये प्रयोग किए जाते हैं।
किंतु उदाहरण के अनुसार वही बोल रहा हूँ कि थोड़ा सा मुझे संशय है, इसीलिए। गुरुजी हम पढ़े हैं, हम पढ़े सत्य सानच प्रत्यय दोनों निरंतरता अर्थ में ही होते हैं और वर्तमान अर्थ में निरंतरता अर्थ में होते हैं। सिर्फ यही अंतर है कि आत्मनेपदी भवति एक परपदी। ये लकार के स्थान पे होते हैं गुरुजी, अस्तु। लकार के स्थान लकार में। अस्तु, नाम किमस्ति एतत् क्रियायाः एवमेव किमपि सूत्रम् अपि अस्ति। क्रियायाः एवं कृत्वा किमपि सूत्रम् अस्ति, तत् केवलं स्मरणे न आयाति। किं वदामि, भवतु अहं दृष्ट्वा सूचयिष्यामि, किन्तु मन्ये एतदेव भवेत् सत्रिसानजन्तयोः न। तृतीयः विकल्पः सु अशोभत इत्यस्य अखण्डपदं किम्? स्वशोभत महोदयः। द्वितीयः विकल्पः अत्र पश्यन्तु, यथा सु आगतं स्वागतं भवति न, तदैव सु अशोभत। अत्रापि यणसन्धिः अभवत् न। उकारान्तस्य परं स्वरः अस्ति। कीदृशः स्वरः? असमानस्वरः। समानस्वरः भवति तदा दीर्घसन्धिः भवति। तत्र तु लेखः अस्ति केवलं इक इत्यस्य अनन्तरं स्वराणां संयोगः भवति, किन्तु कीदृशाः स्वराः? तत्र असमानस्वराः भवेयुः। अयं नियमः कश्चित्। तर्हि अत्र उकारान्तस्य परम् अकारः, अतः सम्यक्। तर्हि इ उ रील् री एतेषां स्थाने क्रमशः य व रल। तर्हि उकारः अस्ति, तर्हि तत्र व अभवत्। तर्हि स्व वकार हलन्त अनन्तरम् अकारः अस्ति, अतः ह्रस्व अकारः एव भविष्यति। तर्हि द्वितीयः विकल्पः स्वशोभत। सर्वैः मन्त्रः भावः भावार्थः च रिक्तस्थानेभ्यः उचितान् विकल्पान् चिनु। अत्र विसर्गः अस्ति अन्ते, तत् चतुर्थः विकल्पः एव। अस्माभिः परिशीलनीयः ग्रहणीयः। भावः मन्त्रः पद विसर्गः अस्ति, तत्र चतुर्थः विकल्पः सम्यक् आम् आम् आम्, चतुर्थः विकल्पः है, किन्तु मन्ये तत्र दातव्यं चेत् त्रिषु लिङ्गेषु दातव्यं। यथा सर्वैः मन्त्रः स्मरणीयः, उत्तरं परिशीलनीयम्, एवं प्रकारेण आम्। न? कथा ग्रहणीया, आम् महोदय। एवं प्रकारेण तत्र भवेत्, तदा आम्, त्रिषु लिङ्गेषु। आम्। भवतु अत्र एतस्य अनुसारम् अनियरप्रत्ययस्य अत्र प्रयोगः अस्ति। अहं वस्त्रं संस्थापितवती इत्यस्य लङ्लकाररूपं चिनुत। प्रथम असंस्थापयत्। असंस्थापयत् प्रथम। प्रथम तु अन्यः। अत्र पश्यन्तु, अत्र सम् इति उपसर्गः अस्ति, अनन्तरं स्थापितवती। स्थापितवती इत्यस्य किं भवति? अस्थापयत् भविष्यति वा न भविष्यति? अस्थापयत्। अनन्तरं ततः पूर्वं सम् उपसर्गः, तर्हि मकारस्य हलन्त अस्ति, तदनन्तरं मकारः, तर्हि पूर्णमकारः समस्थापयत्। तर्हि किं भविष्यति अत्र?
तृतीया अस्ति महोदय। आम्। यतोहि तत्र लङ्लकारे तु एवं भेदः न भवति न, यत् अपठत्, अब वह पढ़ लिया है अथवा पढ़ ली है, पुल्लिंग स्त्रीलिंग का तो कुछ बोध होता नहीं है ना। अत्र केवलं बोधः भवति वतु प्रत्यये, स्थापितवती स्थापितवान्। तर्हि लङ्लकारे भविष्यति चेत् लिङ्ग तद्भेदः तत्र न भवति। अस्थापयत्, अस्थापयत् सम उपसर्गः, तर्हि यत्र मकार हलन्त तदनन्तरं मकारः समस्थापयत्। बालकः मोदमानः क्रीडति इत्यत्र किं प्रष्टुमिच्छति? अट्ठागम होता है ना, किम? लंग लंग लिंग लुंग एक्स ये प्रथम सही लग रहा है। असंस्थापित, असंस्थापिताम, असंस्थापयन् ऐसे चलता है। अच्छा, उपसर्ग आप हाँ, लगाएंगे। एवं एवं, आम्, क्या सम्यक् हो रहा है? सम्यक् वदति। अहम् इति ध्यानमेव न दत्तवान् आसम्। अहं सामान्य एतत्तु एतत् अभवत् नाम प्रथमा विभक्ति एकवचने, समस्थापयत् इति अभवत् तु प्रथमा विभक्ति एकवचने, अरे प्रथमा विभक्ति वदामि, प्रथमपुरुषैकवचने न, प्रथमपुरुषस्य एकवचने। तर्हि यथा अपठत्, अपठताम्, अपठन्, अपठः, पठतम्, अपठत्, अपठम् न, तर्हि अपठम् अत्र विकल्पः एव नास्ति न, तर्हि मूल तस्मादेव अहमपि मन्ये ध्यानं न दत्तं। तत्र विकल्पः यदि भविष्यति चेत् मकार हलन्त अन्ते भविष्यति न, समस्थापयम्। अधुना विकल्पः अधुना अत्र यदि विकल्पः नास्ति चेत् द्वितीयः विकल्पः एव समीचीनः। नाम यः कोऽपि निर्मितवान् सः प्रथमपुरुषैकवचनम् उद्दिश्य एव तथा कृतवान् अस्ति न इति चिन्तयन्तु। एवं कृत्वा करिष्यन्ति चेत् सम्यक् भविष्यति। त्रुटिः तु अस्ति, किन्तु बालकः मोदमानः क्रीडति इत्यत्र क्रीडन् इत्यस्य यथोचितं प्रातिपदिकं मूलशब्दं चिनुत। मोदमान, बालकः मोदमानः क्रीडति इत्यत्र क्रीडन् इत्यस्य यथोचितं ज्ञातवन्तः? महोदय मम महोदय प्रथमः अस्ति किं मोदमान? आम्, यतोहि अत्र किं क्रीडन् न हलन्त अस्ति, मोदमान अपि न हलन्त, तत् प्रथमः विकल्पः अस्ति। आम् आम् आम्, तदेव अत्र पृच्छ्यते। द्वितीयं किं भवति? पुल्लिङ्गे पठन्, गच्छन्, क्रीडन्, खादन्, क्रीडत् इति भवति नाम नपुंसकलिङ्गे, क्रीडन्ति स्त्रीलिङ्गे, अत्र पुल्लिङ्गस्य वार्ता चलति न, अतः एवमेव यथोचितं प्रातिपदिकम् इति वदति यत् किञ्चित् अत्र प्रश्नं ये लिखितवन्तः किञ्चित् काचित् अत्र समस्या वर्तते, एतेषां स्पष्टता नास्ति। स्वयमेव वयं विचिन्त्य कृतवन्तः यत् आम् एवं भविष्यति, किन्तु स्पष्टता नास्ति। ये अत्र प्रश्नं यत् पृष्टवन्तः इति न, नाम अत्र क्रीडति
इत्यस्य यथा क्रीडन् भवति तर्हि अत्र मोदमानः तु एतस्य मोदमानः बालकः, बालकस्य विशेषणमस्ति न? तर्हि एवं प्रकारेण अस्य प्रातिपदिकं पृच्छति। तर्हि अत्रैव प्रथमः विकल्पः एव भविष्यति। सयानः बालः शोभते इत्येतस्य वाक्यस्य द्विवचनवाक्यं चिनुत। शयानौ बालौ शोभेते तृतीय। तत्र बालकः बालकौ बालकाः, शोभते शोभेते शोभन्ते। तर्हि बहुवचने यदि भवति चेत् प्रथमः विकल्पः शयानाः बालाः शोभन्ते, शयानः बालः शोभन्ते न भविष्यति। अत्र शयानः बालः शोभते अथवा शयानाः बालाः शोभन्ते। शयानौ बालौ शोभेते, अत्र तृतीयः विकल्पः समीचीनः। द्विवचनवाक्यं पृच्छते। एकवचनवाक्यं चेत् शयानः बालः शोभते, बहुवचनवाक्यं चेत् शयानः बालः शोभन्ते। पक्ववान् इत्यत्र प्रत्ययः अस्ति। प्रथम प्रत्ययः महोदय। तवतु न यतोहि आम् महोदय। त्वा प्रत्ययः भवति चेत् पक्त्वा न, ता प्रत्ययः भवति चेत् पक्वः। तर्हि अत्र किं भविष्यति? तवतु प्रत्ययः। तत्र पंक्तौ उत्तमाः छात्राः सन्ति। किं भविष्यति स्मिता महोदय? प्रथमा कथायां केचन अनुपमा जी पङ्क्तौ केचन अस्ति महोदय उत्तमाः छात्राः, तत् पङ्क्तौ प्रथमायां द्वितीयः विकल्पः अस्ति महोदय। आम्, द्वितीयः एव, यतोहि पङ्क्तौ पङ्क्ति स्त्रीलिङ्गशब्दः, स्त्रीलिङ्गस्य सप्तमी विभक्ति एकवचने तत्र भवति यथा नदी नद्यां रमा रमायां। तर्हि पङ्क्तिः पङ्क्त्यां न, अरे पङ्क्तिः अत्र पङ्क्तौ अस्ति किन्तु स्त्रीलिङ्ग इकारान्तस्य अस्ति। यथा प्रथमा इति एतस्य मूलशब्दः प्रथमा पङ्क्तिः प्रातिपदिकरूपेण न, प्रथमा। तर्हि अत्र सप्तमी विभक्ति एकवचने प्रथमायाम्। अनन्तरम् उत्तमाः छात्राः सन्ति, बहुवचनं छात्राः, एतेषां विशेषणम् अस्ति उत्तमाः। तर्हि छात्राः पुल्लिङ्गे अपि भवितुं शक्नुवन्ति, स्त्रीलिङ्गे अपि भवितुं शक्नुवन्ति न, यतोहि छात्रा छात्रे छात्राः। तर्हि अत्र काश्चन तु अस्ति, किन्तु तत्र लिखितमस्ति तृतीये विकल्पे, किन्तु प्रथमे काश्चन इति अस्ति। तर्हि तद् न भविष्यति न, कश्चन तु भविष्यति एव न। तर्हि अत्र कानिचन अस्ति, यदि तत्र प्रथमायां पङ्क्तौ कानिचन उत्तमानि गृहाणि सन्ति अथवा एवं भवनानि सन्ति, एवं किमपि नपुंसकलिङ्गे भवति तदा कानिचन। छात्राः सन्ति यतः पुल्लिङ्गस्य वार्ता भवति अथवा स्त्रीलिङ्गस्य। तर्हि केचन इत्यनेन स्पष्टः अभवत् यत् पुल्लिङ्गस्य वार्ता भवति। तर्हि केचन उत्तमाः छात्राः सन्ति। कर्तरि प्रयोगे कर्तृपदं कस्यां विभक्तौ भवति? कर्तरि प्रयोगे कर्तृपदं प्रथमा, कर्तृपदं प्रथमा। अन्ये तृतीयः विकल्पः कर्तृकरणयोस्तृतीया इत्यनेन तृतीया विभक्तिः।
तृतीया महोदय कर्म किम कर्मणि प्रयोगे कर्तृ कर्तरि कर्मणि तृतीय तत् प्रथमा भवति। कर्मणि प्रयोगे तत्र प्रथमा भवति। आम् महोदय। तर्हि तत्र लिखितमेव भवति न कर्तृकरणयोस्तृतीया। तत्र उक्ते कर्तरि अनुक्ते कर्तरि इति भवति न। तथैव अनुक्ते कर्मणि उक्ते कर्मणि, तर्हि सर्वत्र उक्ते प्रथमा, अनुक्ते कर्तरि अस्ति चेत् तृतीया, कर्मणि अस्ति चेत् द्वितीया। किम गुरुजी प्रश्न का मतलब क्या है? एक्टिव वॉइस में तो जो सब्जेक्ट होता है वो प्रथमा में होता है और कर्मणि में जो सब्जेक्ट होता है वो तृतीय विभक्ति में होता है। किम ध्वनिः न आगच्छति भवतीनाम्। अनुपमा जी, भवत्याः नेटवर्क समस्या अस्ति अथवा मम अस्ति न जाने। मध्ये मध्ये किम अत्र तृतीया भविष्यति। कर्तरि प्रयोगे कर्तृ कर्ता तृतीय प्रथमा भवति, कर्म द्वितीया। कर्म द्वितीया विभक्ति भवति। अत्र कर्म प्रथमा भवति। तत्र किमस्ति, अनुक्ते कर्तरि तृतीया, कर्तृकरणयोस्तृतीया इति सूत्रं जानाति वा न जानाति। तत्र कर्तरि प्रयोगे तृतीया विभक्तेः तत्र कर्तृपदस्य निर्देशः भवति। प्रथमायां गुरुजी, यहाँ प्रथमे यहाँ कुछ किम सूत्र यहाँ नहीं दिया गया ना। प्रथमायां विभक्ति अस्ति। अनुक्ते कर्तरि पद में तृतीया होता है ना, उक्त पद में तो प्रथमा ही होगा ना। यहाँ अनुक्ते तो कहा ही नहीं है, प्रथमायां ही होगा। कर्तरि प्रयोगे कर्तृपदम कस्याम। महोदय ये कह रहे हैं कि कर्तरी प्रयोग में कर्ता जो है कौन से विभक्ति में होगा, तो कर्तरी वाक्य में तो कर्ता प्रथमा में होता है। आम सम्यक यहाँ पर ऐसा कुछ कहा नहीं गया, सूत्र भी नहीं कुछ है। आम यथा सम्यक महोदय वदति यत् तत्र अनुक्ते उक्ते इत्यस्य वार्ता न भवति न। तर्हि यदि यत्र वार्ता न भवति तर्हि अत्र सामान्य नियममेव पश्यामः वयं। सम्यक्। तर्हि अत्र प्रथमायामेव इति कुर्मः। विंशः इत्यत्र अस्ति। विंशः नाम आवश्यकं नास्ति यत् नहि सर्वः सर्वं जानाति, सर्वज्ञो नास्ति कश्चन। ममापि सन्देहः भवति यतोहि तत्र अस्ति महोदय पूर्ण। अत्र क्त्वात् मुनल्यप्तु भविष्यति एव न, एकः एव विकल्पः पूर्णप्रत्ययः। अत्र आंग्ले पश्यामः चेत् 20वां न, जैसे पहला दूसरा तीसरा चौथा पांचवा छठा सातवां आठवां वां TH लिखते खलु ना पूर्ण। पहली दूसरी कक्षा में स्पष्ट होता ही नहीं था, लेकिन तीनों जो थे वो ठीक नहीं लगे तो हमने पूर्ण पे टिक कर दिया था। तो अभी पूर्ण प्रत्यय स्पष्ट हुआ कि पांचवा दूसरा तीसरा पूर्ण प्रत्यय। भवान् यन्त्रं क्रीणातु इत्यस्य कर्मणि प्रयोगः भवता यन्त्रं क्रीयताम्। तृतीया।
तत्र क्रीणातु भवता यन्त्रं क्रीणातु भवान् यन्त्रं क्रीयताम् भवता यन्त्रं क्रीयतां भवता यन्त्रं क्रीयन्ताम् तर्हि अत्र यतोहि कर्मणानुसारं तत्र भवति क्रिया तर्हि यन्त्रं क्रीयताम् कर्तरि तृतीया विभक्तेः प्रयोगः तर्हि भवता यन्त्रं क्रीयताम् कवि श्रीमत् इत्यनेन पंचमी विभक्ति एकवचन रूपं चिनुत द्वितीय द्वितीय मतलब हाँ द्वितीय कविः श्रीमतः तत्र यथा पितुः तथा च नाम किं वदन्ति भवतः भवत् शब्द भवति न भवतः पंचमी विभक्तौ षष्ठी विभक्तौ च समानमेव रूपं तथैव अस्ति अत्र हलन्त शब्दरूपं श्रीमत् तर्हि श्रीमतः पंचमी विभक्ति एकवचने कवेः पंचमी विभक्ति एकवचन रूपं कवेः हाँ महोदय प्रथमा तो प्रथमा एव अस्ति तृतीया द्वितीयम् अस्ति और चतुर्थी तृतीया विभक्ति अस्ति तो कवेः श्रीमतः पंचमी भवति महोदय कवेः द्वितीय विकल्प अशुद्धं वाक्यं चिनोतु भवती चत्वारः जनाः आह्वयतु भवती त्रिभिः जनैः विषयं जानामि अच्छा अहं त्रिभिः जनैः विषयं जानामि त्वं त्रीन् जनान् आह्वय सः चतुर्षु जनेषु स्निह्यति किं भविष्यति तृतीय विकल्पः नास्ति शुद्ध नास्ति तृतीय वय अस्ति अत्र अस्ति अशुद्धम् अस्ति त्वम् आह्वय अत्र का शुद्धता त्वं त्रयः न भवती प्रथमः अस्ति महोदय भवती अत्र भवती चत्वारः जनाः आह्वयति प्रथमः अशुद्धमस्ति अत्र प्रथमा विकल्पः शुद्धः आम् आम् भवती चत्वारः स्थाने अत्र द्वितीया विभक्तिः भविष्यति चतुरः जनान् भवती चतुरः जनान् आह्वयतु आह्वयतु इति तु भवति प्रथमा विभक्ति एकवचने तत्र आह्वय मध्यमपुरुषे न अशुद्धता नास्ति अत्र न पठतु पठतां पठन्तु पठन्तु न तर्हि पठ तथैव आह्वय आह्वयतु आह्वय आह्वयानि आह्वानि न तत्र मध्य उत्तमपुरुषे तर्हि अत्र अन्यानि त्रीणि वाक्यानि सम्यक् सन्ति अत्र पूर्वं तु जनाः स्थाने जनान् भवेत् चत्वारः स्थाने तर्हि तथानुसारं भविष्यति चतुरः द्वितीया विभक्तेः बहुवचने तत्र भवति चतुरः चतुरान् जनान् आह्वयति इति न चतुरः जनान् ज्ञातवन्तः भवती चतुरः जनान् किम् प्रथमः शुद्धमस्ति हाँ प्रथमं वाक्यम् अशुद्धमस्ति अत्र भवती चतुरः जनान् आह्वयतु चतुरः चार के लिए द्वितीय भविष्यति किम् वाक्यं यदि करोमि तर्हि भवती चतुराः जनाः आह्वयतु चतुर्शब्दस्य रूपं क्लेवर हाँ महोदय तत्र चतुराः भविष्यति यदि शुद्धं करोमि तर्हि तदा
द्वितीया विभक्ति न प्रथमम् अशुद्धम् अस्ति। न कुतः पश्यति भवती? इसका रूप तीनों लिंगों में अलग अलग, ये पहली बात तो बहुवचन का रूप चलेगा, ठीक। सभी चूंकि तीन से आगे बहुवचन। अब संख्या जब हम लोग देखेंगे 3 4 5 का, तो 3 के प्रथमा में चत्वारः, द्वितीया विभक्ति में चतुरः, तृतीया चतुर्भिः, चतुर्थी चतुर्भ्यः, पंचमी चतुर्भ्यः, षष्ठी चतुर्णाम, सप्तमी चतुर्षु। मुझे जो संशय रहता है वो मैं वहां बता देता हूँ कि हाँ यहाँ संशय है, देख करके बताऊंगा, या फिर ये समस्या, इसमें चतुराह ही होगा, चतुराह नहीं होगा। भवती चतुराह जनान आव्यतु, ये प्रश्न भी आया है, जहां तक टीजीटी या पीजीटी किसी परीक्षा में अनुवाद हेतु आया भी है करने के लिए, पढ़ा है मैंने, मुझे स्मरण है। अब किस परीक्षा में है स्पष्ट नहीं है, किंतु ये है प्रश्न। गंगा पवित्रतमा, सरित्सु सरित्सु पवित्रतमा, सप्तमी सरित्सु पवित्रतम। सरित्सु पवित्रतम, नदियों में पवित्रतम है। भवता पुस्तकम क्रेतव्या, क्रेतव्यः, क्रेतव्यः, क्रेतव्यम्। प्रथमः विकल्प। भवता कर्तव्या, महोदय पुस्तकं क्रेतव्यं। अस्ति, तर्हि क्रेतव्यं, क्रेतव्या न। स्पष्टं। भवता पुस्तकं ये भवता टीका क्रेतव्या न, टीका, अथवा भवता दूरवाणी क्रेतव्या। कर्ता कर्म में थोड़ा भवतः दीपः क्रेतव्यः, क्रेतव्य पुस्तकम् अस्ति खलु, तर्हि अत्र कर्मणानुसारम् अत्र वाक्यं भवति न, तर्हि क्रेतव्यम्। शुभ अन्तिमं प्रश्नम् इदं, शुभ इत्यस्य इति धातोः लृटि भविष्यत्काले त्रिषु पुरुषेषु एकवचनान्तानि रूपाणि चिनुत। शुभ, तीसरा तृतीय विकल्प। अनुपमा जी किं भविष्यति? तृतीय विकल्प शोभते तु यत्र अभवत् लट् लकारे, शोभसे अत्र लट् लकारे प्रथम पुरुषैकवचने, अत्र मध्यम पुरुषैकवचने शोभसे, तत्र विकल्पद्वयम् असम्यक्। शोभे इति अभवत् उत्तम पुरुषैकवचने, अतः त्रयः विकल्पाः न सन्ति चेत् शोभिष्यते, शोभिष्यसे, शोभिष्ये न, तर्हि एतद्देव भविष्यति। एवमेव अहं PDF तु प्रेषितवान् एव आसम्। अस्तु, एतत् अन्तिमं कार्यं। माता प्रतिष्ठितं कार्यालयम् अगच्छत् इत्यस्मिन् वाक्ये प्रतिष्ठितम् इति कीदृशं पदम्? तिङन्तम्, अव्ययपदं, सर्वनाम, विशेषणम्। विशेषणम् अस्ति महोदय। आम्, अत्र विशेषणपदम् अस्ति, सम्यक्। अस्तु, तर्हि एतावत् उक्त्वा एव वयं विरमामः। शान्तिमन्त्रम् अर्चना महोदय, भवती यद्य शान्तिमन्त्रं करोतु। सर्वे भवन्तु सुखिनः, सर्वे भवन्तु निरामयः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःख भाग् भवेत्। स्मिता महोदय, भवती। आम् महोदय। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। सर्वे सन्तु निरामयाः न? आम् महोदय। इत्युक्ते तत्र
तत्र केऽपि रोगिणः न भवन्तु, सर्वेपि निरोगिणः सन्तु, एतदेव वदति सर्वे सन्तु निरामयाः। अस्तु, तर्हि वयं शान्तिमन्त्रः भवत्येव। तर्हि अन्यस्य कस्यापि प्रश्नः तु नास्ति? श्वः अवकाशः अस्ति महोदय वा कक्षा अस्ति? श्वस्तनविषये तु यथा पश्यामि व्यस्तता भविष्यति। अद्य तु एका गोष्ठी आसीत्, किन्तु तस्य सूचना न भवत् पुनः, एतदर्थम् अहं तत्र न गतवान्। श्वः यदि तो कक्षा हो सकती है महोदय, कल अवकाश की जरूरत नहीं, थोड़ा रिवीजन हो जाएगा तो हम 27 तारीख को परीक्षा दे पाएंगे ठीक से। अस्तु, यथा पश्यामि, यदि समयः भविष्यति चेत्। द्वितीयम्, अस्मिन् मासे पुनः कक्षा संग्रहणीया अस्ति, कक्षा संग्रहणं करणीयं। तो अहं चिन्तयन् अस्मि प्रथम स्तरस्य एव पाठयिष्यामि। द्वितीयस्तरे तावत् न तु पाठयितुं मनः भवति, न तु तावत् छात्राः एव आगच्छन्ति प्रतिभागिनः। तदर्थं प्रथम स्तर किं द्वितीय स्तरीय आप पढ़ाएं महोदय। और अगर समय भी अगर थोड़ा रहे, 8 वाला नहीं सो तो 5 बजे की कक्षा अगर मिलती है, ये थोड़ा व्यस्त समय होता है महोदय, थोड़ा सा सबका खाने का, तो हम रोज तो नहीं आ पा रहे, थोड़े थोड़े गैप हो रही है, तो सम्यक ठीक से प्रकारे हम कॉन्सेंट्रेट नहीं कर पाते हैं। भवती नाम यूट्यूब माध्यमेन तु मम तु द्रष्टुं शक्नोति, अन्येषां विषये न जानामि। तत्र इतोपि केचन सन्ति स्थापयन्ति, किन्तु चिन्तयामि सम्यक् अस्ति। समयस्य विषये किम् अस्ति यत् शीघ्रमेव व्याकरणकक्षा अपि आरम्भः भविष्यति। तु तस्य महोदयस्य अपि कथनम् आसीत् यत् 8:00 व्याकरणकक्षा भवेत्। तर्हि महोदयस्य स्वास्थ्यम् असमीचीनम् आसीत्, अन्यथा तु 20 दिनाङ्कात् परमेव तस्य आरम्भः आसीत् व्याकरणकक्षायाः। तु तस्मात् यदि महोदयस्य स्वास्थ्यं समीचीनं भवति चेत् इदानीं तु अस्मिन् मासे यदि परश्वः तु समाप्ता एव भविष्यति, तर्हि 7:00 मन्ये 8:00 व्याकरणकक्षा चलिष्यति। तर्हि अग्रिमे सत्रे यदि एवं रूपेण चलिष्यति चेत् 7:00 8:00 मम अहं चिन्तयामि। तो किमस्ति यत् ततः पूर्वं भवति चेत् ममापि मध्ये मध्ये व्यस्तता भवति बहु। सायङ्काले कुत्रापि भवामि अथवा प्रातःकाले भवेत् 8:00 9:00 सः अपि समयः समीचीनः भवति, येन कुत्रापि भवतु समये तत्र आगन्तव्यं भवति। प्रातःकाले सर्वेपि ये प्रायशः आगच्छन्ति पठितुं समयेन आगच्छन्ति अपि, द्वितीयं तत्र निरन्तरता अपि भवति। ममापि दिनचर्या सम्यक् भवति, कक्षा भवति प्रातःकाले, अन्यथा तु यदा कदा अद्य यथा जागरणं तु अभवत् 6:00 प्रायः एवमेव, किन्तु स्नानादिकम् अद्य बहु विलम्बेन जातं। किमर्थं? यतोहि पठनासं, पठने मनः यदा रमते तदा तु मनः ध्यानमेव न गच्छति, यत्किमपि करणीयमपि अस्ति। तथा प्रातःकालीनः समयः अपि सम्यक् भवति। पश्यामि किं भविष्यति, किन्तु पूर्वं तु तर्हि किं प्रथमस्तरस्य एव पाठयामि अथवा द्वितीयस्तरस्य? द्वितीयस्तरं महोदय, प्रथमः तु थोड़ा सम्यक् स्पष्टं जानामि, द्वितीयस्तरः किञ्चित् क्लिष्टम्, अतः प्रत्ययः अपि सन्ति। किमस्ति, यदि एकवारं ये पठन्ति सर्वेपि द्वितीयस्तरे, ते एव पुनः आगच्छन्ति, तदा सम्यक् भवति, येन शीघ्रम् आरम्भेत् तावत् रूपेण क्लिष्टता न भवति, तावती क्लिष्टता न भवति, किन्तु अनन्तरं शनैः परिमार्जनं भवति। तु मम कृतेपि लाभः, भवतां कृतेपि लाभः, किन्तु केऽपि तत्र पुरातनाः भवन्ति एव न प्रायशः, तस्मात् समस्या भवति। भवतु नाम यथा भविष्यति अहं सूचयिष्यामि।
अस्तु तर्हि नमो नमः। वयं पुनः मिलामः। पुनः मिला। शुभरात्रिः। हमें आपकी शुरू से कक्षा जो अभी अंत तक हुई है उनकी लिंक हम अपने ग्रुप में है क्या महोदय? जो ये कक्षा शुरू में हुई थी, शुरुआत के दिन से अब तक के पूरे रिकॉर्डिंग यूट्यूब पे है क्या? हाँ हाँ, यूट्यूब पर है ये। अभी ये जो क्लास समाप्त हो रही है ये अभी मैं अपलोड कर दूंगा, क्योंकि बीच में कुछ दिनों से नेटवर्क की समस्या आ रही थी, तो अब मैं लाइव नहीं करता, नहीं पहले लाइव भी कर देता था। तो जी इसका महोदय, आगे की कक्षाएं आपके इसके उसी पूर्व, चैनल पे हमें सारी कक्षाएं मिल जाएगी। हाँ तो इसी हम पर आपको सब्सक्राइब कर लेंगे। प्लेलिस्ट के रूप में क्रमशः, प्लेलिस्ट तो इसकी नहीं बनाया है मैंने, लेकिन आप एक आध वीडियो लाइव होगा, एक दो, बाकी सब आपको वीडियो में होम के बाद जब आप खोलेंगी तो वीडियो वाले पोर्शन में जाने पर कुछ अभिज्ञान शाकुंतल के हैं, वो भी 4-5 दिनों से, क्या 1 हफ्ते हो गए मुझे लगता है, कक्षा उसकी भी नहीं चल रही है व्यस्ततावशात। इन दोनों जी रामायण, महोदय, वाल्मीकि रामायण पढ़ने में मन लग गया है, तो अब उठते हैं तो फिर उससे उसी में जुट जाते हैं। वही पढ़ ही रहा था, अचानक ध्यान ही नहीं दिया, हम कहे तो समय होने वाला है, तो इसलिए कक्षा लिया। फिर अभी फिर उसे में जुटेंगे। करीब 1-1.5 महीने लग रहा है कि इसको पढ़ने में लगेंगे, क्योंकि मैं पढ़ता हूँ तो विस्तृत रूप से पढ़ता हूँ, तो शोध की दृष्टि जो भी हो, 22 तारीख के आसपास से पहले कुछ भूमिका वगैरह पढ़ चुका था, 22 से निरंतरता आ गई है। भगवान श्री रामचंद्र जी के मूर्ति सम्यक् अस्ति वा? तर्हि तस्मात् अब एव किमस्ति, यत् किञ्चित् पूर्वं पठनमपि करणीयं भवति, तदेव न भवति, तस्मादेव अभिज्ञानशाकुन्तलस्य कक्षा न चलति न, यतोहि उत्तिष्ठामि तदा। महोदय, लिंक नास्ति, अभिज्ञान शाकुंतल की लिंक नहीं आई, तो हमें लगा कि अभी कक्षा बंद हो गया। हाँ, अभी कुछ दिनों से 1 सप्ताह से बंद है और समय मिल नहीं पा रहा। सोचता हूँ कि रिकॉर्डिंग कर लूँगा, लेकिन फिर बीच बीच में कुछ अचानक सूचना आती है। 11 बजे से कार्यक्रम है कोई, तो 10:30 बजे आ जाता है कि जो है अब आप लोगों को